चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम्
मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर चन्द्र
सृष्टिविधायकं पुनरेव पालन तत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि
स्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनम् शृञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगळं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष
भयजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परं संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम्
हर्षवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनम् शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम्
यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर
चन्द्रशेखर चन्द्रशेखर रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्ग श्रीकर सिक्त शुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वर कुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनम् शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रद
त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजितां ग्रिसरोरुहम् देवसिन्धुतरङ्ग श्रीकर सिक्त शुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगळं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम्
चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनम् शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम्
चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजतात्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासम्
वासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि माम् चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजितां घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् क्षेळनीलगडं परश्वधधारिणं मृगधारिणम् चन्द्रशेखर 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 पाहि माम् कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखर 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 रक्ष माम् भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखर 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 पाहि माम् मृत्युभीत
वीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर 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 पाहि माम् विश्वसृष्टिविधायकं पुनरेव पालनतत्परम् संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पतेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः हत्नतः।